जंतुर्गास्तानि धर्माणि पठमान्यासन्न ओहनागं महिमानः सदन्तरे पूर्वेशाप्याः सन्तु देवाः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ कात्यायने च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् सेवन्तिकामकुलं पटवादलक्ष्ये पुण्यगजादिगर्भीरसालपुष्पै देवप्रवालतुलसीदलं गिरिभिः त्वां पूजयामि जगदीश्वरमे प्रसीदो नानासुगन्धिपुष्पाणि यथा कालभवानि च पुष्पाञ्जलिर्मया दत्त्वा गृहाण परमेश्वरो ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वराय पूज